सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाभयप्रथं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रपुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कनं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणम् विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समार्पितं पराशया निरन्तरं सुरासुरैः सुपुत्र वामलोचनैः भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावनमाशु कामदं स्तोत्रं पठेदे तदजस्रमादरात् पुत्रीकलत्रस्वजनेषु मैत्री पुमान् भवेदि कदन्तवरप्रसादात् इति श्रीमच्छङ्कराचार्यविरचितम् दारिद्र्यदहनगणपतिस्तोत्रं सम्पूर्णम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रपुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुरप्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणं विरिञ्चिविष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समार्पितं पराशया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखिष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावनमाशु कामदं स्तोत्रं पठेदि तदजस्रमादरात् पुत्री-कलत्र-स्वजनेशुमैत्री-पुमान्-भवेदे-कदंत-वरप्रसादात् पुत्रीकलत्रस्वजनेषु मैत्रीपुमान् भवेदेकदन्तवरप्रसादात् इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहनगणपतिस्तोत्रं सम्पूर्णम्